सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमस्य दशकस्य सप्तमः श्लोकः। श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठामिति द्रुहिणवर्णितस्वगुणबहिमा पाहि माम्। पदच्छेदः। श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदम् उपैषि दिष्ट्या दृशोः कुरुष्व धियम् आशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितस्वगुणबहिमा पाहि माम्। अन्वयः। हे श्रुतिप्रकरदर्शितप्रचुरवैभव, हे श्रीपते, हे हरे जय जय, हे प्रभो दिष्ट्या दृशोः पदम् उपैषि आशु मे धियं भुवननिर्मितौ कर्मठां कुरुष्व इति द्रुहिणवर्णितस्वगुणबहिमा त्वं मां पाहि। ब्रह्मणा दृष्टं भगवद्रूपं कविना वर्णितम्। भगवन्तं दृष्ट्वा विधिः तं स्तौति। भागवते तृतीये स्कन्धे नवमे अध्याये ब्रह्मस्तुतौ 25 श्लोकाः सन्ति। एवं भगवद्रूपं दृष्टवतः विधेः प्रवृत्तिं वर्णयन् कविः नारायणभट्टपादः भगवन्तं प्रार्थयते। आरम्भे सम्बोधनपदानि सन्ति। भगवतः दिव्यमङ्गलविग्रहं दृष्ट्वा सन्तोषातिरेकेण भगवन्नामानि बहूनि उक्त्वा कीर्तयति। हे श्रुतिप्रकरदर्शितप्रचुरवैभव, श्रुतीनां वेदानां प्रकरैः समूहैः दर्शितं प्रतिपादितं प्रकीर्तितं प्रचुरं प्रभूतं वैभवं माहात्म्यं जगत्सृष्ट्यादि सामर्थ्यं यस्य तथाविध प्रचुरं नाम बहुलं प्रभूत विभवस्य भावः वैभवम् अथवा विभोर्भावः वैभवं महिमा इत्यर्थः। उपनिषद्वाक्यसमूहैः लक्षणया प्रतिपादितम् अतिशयेन महत्त्वं यस्य तथाविध वेदवाक्यानां समूहैः प्रतिपादित प्रभूत जगत्सृष्ट्यादि सामर्थ्यशालिन्। एवमपि व्यञ्ज्यते यत् तव वैभवं न मया नूतनतया किमपि प्रकीर्त्यते, सर्वं पूर्वमेव श्रुतिषु प्रतिपादितमस्ति इति। हे श्रुतिप्रकरदर्शितप्रचुरवैभव, हे श्रीपते, श्रियः लक्ष्म्याः पतिः श्रीपतिः तथाविध, हे लक्ष्मीवल्लभ, हे रमाकान्त, जगदनुग्राहक, हरे सर्वपापहर, हरति पापानि इति हरिः, जगत्संहर्ता इत्यर्थः। श्रीपतिः इत्यस्य जगदनुग्राहकः इत्यर्थः, हरिः इत्यस्य जगत्संहर्ता इत्यपि अर्थं कल्पयितुं शक्यते। जय जय, त्वं सर्वोत्कर्षेण वर्तस्व, उत्कर्षम् आविष्कुरु। विधेः हर्षावेशसम्भ्रमात् अत्र जय जय इति द्विरुक्तिः। हे प्रभो, हे ईश्वर, दिष्ट्या त्वं मम दृशोः पदम् उपैषि। दिष्ट्या भाग्येन, मम भाग्यवशात्, दिष्ट्या इति अव्ययं पदम्। त्वं मम दृशोः पदं, मम नेत्रयोः पदं, गोचरतां नयनगोचरतां विषयताम् उपैषि
त्वं प्राप्तः असि। उपपूर्वकात् इणुगतौ इत्यस्मात् लट्लकारे परस्मैपदे मध्यमपुरुषे एकवचनम्। भाग्यवशात् तव दर्शनमभवत् इत्यर्थः। अग्रे उच्यते आशु मे धियं भुवननिर्मितौ कर्मठां कुरुष्व। आशु शीघ्रं मे मम अनन्यशरणस्य ब्रह्मणः धियं बुद्धिं भुवननिर्मितौ भुवनानां निर्मितौ जगत्सृष्टौ चतुर्दशानां लोकानां निर्माणे कर्मठां समर्थां कर्मकुशलां। कर्मठ इति अठच् प्रत्ययान्तशब्दः। अत्र धियम् इत्यनुसारं कर्मठाम् इति स्त्रीलिङ्गे द्वितीया विभक्तौ एकवचने। आशु मे धियं भुवननिर्मितौ कर्मठां कुरुष्व विधेहि कुरु। कृञः प्रार्थनायां लोट्लकारे आत्मनेपदे मध्यमपुरुष एकवचनं। प्रपञ्चनिर्माणे ज्ञानं प्रदाय अनुगृहाण इति यावत् इति अनेन प्रकारेण एतावत्पर्यन्तं ब्रह्मदेवस्य स्तुतिरासीत्। अग्रे भट्टतिरिवर्यस्य प्रार्थना अस्ति। त्वं द्रुहिणवर्णितस्वगुणबंहिमा मां पाहि। अनेन प्रकारेण द्रुहिणवर्णितस्वगुणबंहिमा द्रुहिणेन ब्रह्मणा वर्णितः संस्तुतः स्वस्य गुणानाम् ऐश्वर्यादीनां बहिमा बाहुल्यं यस्य सः त्वं ब्रह्मणा संस्तुताः ये ऐश्वर्यादयः स्वगुणाः तद्बहुलः इत्यर्थः। बहुलशब्दात् अत्र इमानिच् प्रत्ययः बहुलशब्दस्य बहादेशः। द्रुहिणवर्णित स्वगुणबंहिमा त्वं माम् अनन्यशरणं त्वद्गुणान् एवं वर्णयन्तं मां पाहि रक्ष। पारक्षण इत्यस्मात् प्रार्थनायां लोट्लकारे परस्मैपदे मध्यमपुरुष एकवचनं। त्वं ब्रह्माणं यथा त्वदीयम् अतिमोहनं रूपं प्रदर्श्य तोषितवान् तद्वत् मां तदेव रूपं प्रदर्श्य कृतार्थं कुरु इति भावः। हे श्रुतिसमूहवर्णित सामर्थ्यशालिन्, हे लक्ष्मीपते, हे सर्वपापहर, त्वं सर्वोत्कर्षेण वर्तस्व। हे भगवन्, मम भाग्यातिरेकेण त्वम् अस्मन्नेत्रयोः गोचरतां प्राप्तोऽसि। आशु मम बुद्धिं भुवनानां निर्मितौ समर्थां कुरुष्व। इत्येवं ब्रह्मणा वर्णित अनन्तगुणः त्वम् अनन्यशरणं मां रक्ष इति कविः प्रार्थयते इति सारः आचार्यैः सूचितः। श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठामिति द्रुहिणवर्णितस्वगुणबंहिमा पाहि माम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।